श्रीस्वर्णगौरी स्तोत्रम् गौरी गणेशजननी गिरिराजतनुद्भवा गुहाम्बिका जगन्माता वीरभद्रा प्रसू विश्वाव्यापिनी विश्वरूपिणी अष्टमूर्त्यात्मिका कष्टदारिद्रशमनी शिवा शाम्भवी शङ्करी भवानी भद्रदायिनी माङ्गल्यदायिनी सर्वमङ्गला अम्बुजासिनी माहेश्वरी महामाया मन्त्राराध्या महाबला हिमाद्रिजा हैमवती पार्वती पापनाशिनी नारायणानुजा नित्या नित्यानिरीशा निर्मलाम्बिका मृणाणि मुनिसंसेव्या मानि मेनकात्मजा कुमारी कन्यका दुर्गा कलिदोषनिषूदिनी कात्यायिनी पूर्णा कल्याणी कमलार्चिता सती सर्वमयी चैव सौभाग्यदा सरस्वती अमरा अमरसंसेव्या अन्नपूर्णा अमृतेश्वरी अखिलागमसंसेव्या सुखसच्चित्सुधारसा बाल्याराधितभूतेशा भानुकोटसमद्युतिः हिरण्मयी परा सूक्ष्मा शीतांशुकृतशेखरा हरिद्राकुङ्कुमाराध्या सर्वकालसुमङ्गली सर्वबोधप्रदा सामशिका वेदान्तलक्षणा कर्मब्रह्ममयी कामकलनकाङ्क्षितार्थदा चन्द्रार्कयुतताटङ्का चिदम्बरशरीरिणी श्रीचक्रवासिनी देवी कलाकामेश्वरप्रिया मारारि अतिप्रियार्दाङ्गी मार्कण्डेयवरप्रदा पुत्रपौत्रप्रदा पुण्यपुरुषार्थप्रदायिनी सत्यधर्मरता सर्वसाक्षिणी सर्वरूपिणी श्यामला बगला चण्डी मातृका भगमालिनी शूलिनी विरजा स्वाहा स्वदा प्रत्यङ्गिराम्बिका आर्या दाक्षायिणी दीक्षा सर्ववस्तुत्तमोत्तमा शिवाभिधानश्रीविद्या प्रणवार्थस्वरूपिणी लीङ्कारिनादरूपा च त्रिपुरा त्रिगुणेश्वरी सुन्दरी स्वर्णगौरी च षोडशाक्षरदेवता इति श्रीस्वर्णगौरी अष्टोत्तरशतनामस्तोत्रम् ಸಂಪೂರ್ಣ ಈ ಶ್ಲೋಕ ನಿಮಗೆಲ್ಲ ಇಷ್ಟ ಆದ ಪಕ್ಷದಲ್ಲಿ ಲೈಕ್ ಮಾಡಿ ಹಾಗೂ ಈ ಚಾನಲ್ನ ಸಬ್ಸ್ಕ್ರೈಬ್ ಇದ್ದ ಪಕ್ಷದಲ್ಲಿ ದಯವಿಟ್ಟು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿಕೊಳ್ಳಿ ಈ ಹಿಂದೆ ಉದ್ಯೋಗವರ್ಧಿನಿ ಶ್ಲೋಕ ಹಾಕಿದ್ದೆ ಅದನ್ನು ನೀವೆಲ್ಲ ನೋಡಿದ್ದೀರಾ ಧನ್ಯವಾದಗಳು ಮತ್ತು ಕಮಲಕೃಷ್ಣ ಸುತಿನೂ ನೋಡಿದ್ದೀರಾ ನಿಮ್ಮೆಲ್ಲರಿಗೂ ಹುತ್ಪೂರ್ಕವಾದ ಧನ್ಯವಾದಗಳು ಗೌರಿ ಗಣೇಶ ಹಬ್ಬದ ಆರ್ಥಿಕ ಶುಭಾಶಯಗಳು ಧನ್ಯವಾದಗಳು